शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिद्ध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वागदीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं झं जम्बनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। ॐ तत्सत्। ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिद्ध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वागदीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं झं जम्बनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरी तंत्रे शिव पार्वती संवादे कुञ्जिका स्तोत्रं संपूर्णम्। ओम तत्सत्, ओम तत्सत्, ओम तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभम्। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा। इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं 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 नादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरी तंत्रे शिव पार्वती संवादे कुञ्जिका स्तोत्रं संपूर्णम्। ॐ तत्सत्, ॐ तत्सत्, ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभम्। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा। इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 कारुरूपिण्ये झं झं झम्ब नादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। ॐ तत्सत्। ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा। इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 कारुरूपिण्ये झं झं झम्ब नादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। ॐ तत्सत्। ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा। इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी। नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी। विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी। क्रां क्रीं क्रूं कालिका देवी। शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं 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 नादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं। ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा। सां सीं सूं सप्तती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे। अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। ॐ तत्सत्। ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं। न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चय। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चय ज्वल हं सं लं शं फट् स्वाहा। इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी। नमः कैटभहारिण्ये नमस्ते महिषार्दिनी। नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी। विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी। क्रां क्रीं क्रूं कालिका देवी। शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं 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 नादिनी। भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं। ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा। सां सीं सूं सप्तती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे। अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। ॐ तत्सत्। ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं। न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये जं झं जम्ब नादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये जं झं जम्ब नादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मंत्र सिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्र जागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं। न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं झं जम्बनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्रं सम्पूर्णम्। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रम् उत्तमम्। येन मन्त्रप्रभावेण चण्डी जाप शुभो भवेत्। न कवचं नर्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न्यासो न च वार्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवनामपि दुर्लभं। गोपनीयं प्रयत्नेन सुयोनिरीव पार्वती। मारणं मोहनं वश्यं स्तम्भन्नोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रम् उत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चै। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चै ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिनी नमः कैटभहारिण्ये नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी। जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्ये बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चय चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नीं वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं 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 काररूपिण्ये झं झं जम्बनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं वीं हं शं ध्वजाग्रं ध्वजाग्रं त्रोटय त्रोटय दीपतं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्सती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकाया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा। इति श्रीरुद्रामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रं सम्पूर्णम्। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्।